35वां अध्याय। शिव सहस्त्रनाम स्तोत्र। ऋषियों ने पूछा, हे सूत जी, भगवान श्री हरि विष्णु ने जिन सहस्त्र नाम स्तोत्रों द्वारा त्रिलोकीनाथ भगवान शिव को प्रसन्न किया था और जिसके प्रभाव स्वरूप उन्हें सुदर्शन चक्र प्रदान किया, उनका महात्म्य हमें सुनाइए। ऋषियों के प्रश्नों का उत्तर देते हुए सूत जी बोले, हे ऋषिगणों, त्रिलोकीनाथ कल्याणकारी भक्तवत्सल भगवान शिव को प्रसन्न करने वाले शिव जी के सहस्त्र नाम मैं आपको सुनाता हूँ। शिवः हरः मृडः रुद्रः पुष्करः पुष्पलोचनः अथिर्गम्यः सदाचारः शर्वः शंभुः महेश्वरः चंद्रपीडः चंद्रमौली विश्वम्भरेश्वरः वेदांत सारसंदोह कपाली नीललोहितः ध्यानाधारः अपरिच्छेद्यः गौरीभर्ता गणेश्वरः अष्टमूर्तिः विश्वमूर्तिः त्रिवर्ग स्वर्ग साधनः ज्ञानगम्यः दृढ़प्रज्ञः देवदेवः त्रिलोचनः वामदेवः महादेवः पटुः परिव्रीडः दृढ़ः विश्वरूप विरूपाक्षः वागीशः शुचिसत्तमः सर्वप्रमाण संवादी वृषांकः वृषवाहनः ईशः पिनाकी खट्वांगी चित्रवेशः चिरंतनः तमोहरः महायोगी गोप्ता ब्रह्मा धूर्जटी कालकालः कृतिवासः सुभगः प्रणवात्मकः उन्नघ्रः पुरुषः जुष्यः दुर्वासः पुरुषासनः दिव्यायुधः स्कंदगुरुः परमेष्टि परात्परः अनादिमध्यनिधनः गिरीशः गिरिजाधवः कुबेरबन्धुः श्रीकण्ठः लोकवर्णोत्तमः मृदुः समाधिवेद्यः कोदण्डी नीलकण्ठ परश्वधी विशालाक्षः मृगव्याघः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रभीत उग्रः पशुपतिः ताक्षर्यः प्रियभक्तः परन्तपः दाता दयाकरः दक्षः कपर्दी कामशासनः शमशाननिलयः सूक्ष्मः शमशानस्थः महेश्वरः लोककर्ता मृगपतिः महाकर्ता महाऔषधि उत्तरः गोपतिः गोप्ताः ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपः अमृतपः सौम्यः महातेजः महाद्युतिः तेजोमयः अमृतमयः अन्नमयः सुधापति अजातशत्रुः आलोकः संभाव्यः हव्यवाहनः लोककरः वेदकरः सूत्रकारः सनातनः महर्षि कपिलाचार्यः विश्वदीप्तिः त्रिलोचनः पिनाकपाणिः भूदेवः स्वस्तिदः स्वस्तिकृत सुधिः धात्रिधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृक् विश्वसृक् सर्गः कणिर्कारप्रियः कविः शाखः विशाखः गोशाखः शिवः भिषग्नूतमः गंगाप्लवोदकः भव्यः पुष्कलः स्थपतिः स्थिरः विजितात्मा विधेयात्मा भूतवाहन सारथिः सगणः गणकायः सुकीर्तिः छिन्न संशयः कामदेवः कामपालः भस्मोदधूलित विग्रहः भस्मप्रियः भस्मशायी कामी कांतः कृतागमः समावर्तः अनिवृतात्मा धर्मपुंजः सदाशिवः अकल्मषः
चतुर्बाहु दुरावासः दुरासदः दुर्लभः दुर्गमः दुर्गः सर्वायुध विशारदः अध्यात्मयोग निलयः सुतंतु तंतुवर्धनः शुभांगः लोकसारंगः जगदीशः जनार्दनः भस्म शुद्धिकरः मेरुः ओजस्वी शुद्ध विग्रह असाध्यः साधु साध्यः भृत्य मर्कट रूप धृक् हिरण्यरेतः पौराणः रिपु जीवहरः बलि महाहृदः महागर्तः सिद्ध वृंदार वंदितः व्याघ्र चर्मांबरः व्याली महाभूतः महानिधि अमृताशः अमृतवपुः पांचजन्य प्रभंजन पंचविशंति तत्वस्थः पारिजातः परावरः सुलभः सुव्रतः शूरः ब्रह्मवेद निधि वर्णाश्रम गुरुः वर्णि शत्रुजित शत्रुतापनः आश्रमः शपणम श्यामः ज्ञानवान अचलेश्वरः प्रमाणभूतः दुर्गेयः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराशिः गुणाकरः सत्यः सत्यपरः अदीनः धर्मांगः धर्मसाधनः अनंतदृष्टिः आनंद दंडः दमयिता दमः अभिवाद्यः महामायः विश्वकर्म विशारदः वीतरागः विनितात्मा तपस्वी भूतभावनः उन्मत्वेषः प्रच्छन्नः जितकामः अजितप्रियः कल्याण प्रकृतिः कल्पः सर्वलोक प्रजापतिः तरस्वी तारकः धीमान प्रधानः प्रभुः अव्ययः लोकपालः अंतर्हितात्मा कल्पादिः कमलक्षणः वेदशास्त्रार्थ तत्वज्ञः अनियमः नियताश्रयः चंद्रः सूर्यः शनिः केतुः वरांगः विद्रुमच्छविः भक्तिवश्यः परब्रह्म मृगबाणार्पणः अनघः अद्रिः अद्रयालयः कांतः परमात्मा जगद्गुरुः सर्वकर्मालयः तुष्टः मंगल्यः मंगलावृतः महातपः दीर्घत्पाः अस्थविष्ठः अस्थविरो ध्रुवः अह संवत्सरः व्याप्तिः प्रमाणम परमं तपः संवत्सरकरः मंत्र प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेतः महाबलः योगी योग्यः महातेजः सिद्धिः सर्वादि अग्रह वसुः वसुमनः सत्यः सर्वपापहरोहरः सुकीर्ति शोभनः श्रीमान वेदांग वेदविन्मुनिः भ्राजिष्णुः भोजनम भोक्ता लोकनाथ दुराधरः अमृतः शाश्वतः शांतः बाणहस्तः प्रतापवान कमंडलुधरः धन्वी आवागमन सगोचरः अतीन्द्रियो महामायः सर्वावासः चतुष्पथः कालयोगी महानादः महोत्साहो महाबलः महाबुद्धि महावीर्यः भूतचारी पुरंदरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान सवाचार्य मनोगतिः बहुश्रुतः अमहामायः नियतात्मा ध्रुवो ध्रुवः उजस्ते ज्योतिधरः जनकः सर्वशासनः नृत्यप्रियः नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरः बुधः मंत्रः समानः सारसंपलवः युगादिकृद्युगावर्त गंभीरः वृषवाहनः इष्टः अविशिष्टः शिष्टेष्टः सुलभः सारशोधनः
तीर्थरूपः तीर्थनामा तीर्थदृश्यः तीर्थर्दः अपान्निधिः अधिष्ठानं दुर्जयः जयकाल्वितः प्रतिष्ठितः प्रमाणज्ञः हिरण्यकवचः हरिः विमोचनः सूरगणः विद्येशः बिन्दुसंश्रयः बालरूपः अबलोन्मतः अविकर्ता गहनः गुहः करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायः व्यवस्थानः स्थानदः जगदादिजः गुरुदः ललितः अभेदः भवात्मात्मनि संस्थितः वीरेश्वरः वीरभद्रः वीरासन विधि विराट वीरचूड़ामणिः वेता चिदानंद नदीधरः आज्ञाधारः त्रिशूली शिपिविष्टः शिवालयः वालखिल्यः महाचापः तिग्मांशुः बधिरः खगः अभिरामः सुशरणः सुब्रह्मण्यः सुधापतिः मघवान कौशिकः गुमान विरामः सर्वसाधनः ललाटाक्षः विश्वदेहः सारः संसार चक्रभृत अमोघदंडः मध्यस्थः हिरण्यः ब्रह्मवर्चसे परमार्थः परोमायी शंबरः व्याघ्रलोचनः रुचिः विरचिः स्वरबंधु वाचस्पति अहर्पतिः रविः विरोचनः स्कंदः शास्ता वैवस्वतो यमः युक्तिरुन्नकीर्तिः सानुरागः परंजयः कैलासधीपतिः कांतः सविता रविलोचनः विद्वत्मः वीतभयः विश्वभर्ता अनिवारितः नित्यः नियतकल्याणः पुण्यश्रवणकीर्तनः दुरश्रवः विश्वसः ध्येयः दुःस्वप्ननाशनः उत्तारणः दुष्कृतिः विज्ञेयः दुस्सहः अभवः अनादिः भूर्भुवलक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरः रुचिरागंध जननः जन्मजन्मादि प्रीतिमान नीतिमान ध्रुवः वसिष्ठः कश्यपः भानुः भीमः भीमपराक्रमः प्रणवः सत्पथाचारः महाकोश महाधनः जन्माधिपः महादेवः सकलागम पारगः तत्त्वम् तत्त्ववित् एकात्मा विभुः विश्वभूषणं ऋषिः ब्राह्मणः ऐश्वर्यजन्म मृत्युजरातिगः पंचयज्ञसमुत्पत्तिः विश्वेश्वः विमलोदयः आत्मयोनि अनाद्यन्तः वत्सलः भक्तलोकधृक् गायत्रीवल्लभः प्रांशु विश्वावासः प्रभाकरः शिशुः गिरिरथः सम्राट सुषेणः सूरशत्रुः अमोघरिष्टनेमिः कुमुदः विगतज्वरः स्वयं ज्योतिस्तनुज्योतिः आत्मज्योतिः अचंचलः पिंगलः कपिलश्मश्रुः भालनेत्र त्रयीतनुः ज्ञानस्कंदो महानितिः विश्वोत्पत्तिः उपप्लवः भगो विवस्वानादित्यः योगपारः दिवस्पतिः कल्याणगुणनामा पापः पुण्यदर्शनः उदारकीर्तिः उद्योगी सद्योगी सदसन्मयः नक्षत्रमाली नाकेशः स्वाधिष्ठानपदाश्रयः पवित्रपापहारी मणिपुरः नभोगतिः हृत्पुण्डरीकमासिनः शक्रः शान्तः वृषाकपिः उष्णः गृहपतिः कृष्णः समर्थ अनर्थनाशनः अधर्मशत्रुः अज्ञेयः पुरुहूतः पुरुश्रुतः ब्रह्मगर्भः बृहद्गर्भः धर्मधेनुः धनागमः
जगत्तितैषि सूकतः कुमारः कुशलागमः हिरण्यवर्ण्यो ज्योतिष्मान् नानाभूतरतः ध्वनिः अरागः नयनाध्यक्षः विश्वामित्रः धनेश्वरः ब्रह्मज्योतिः वसुधामा महाज्योतिर्नूतमः मातामहः मातारीश्वरनभस्वान् नागहारधिक पुलस्तयः पुलः अगस्त्यः जातुकर्णयः पराशरः निरावरणनिर्वारः वैरञ्च्यः विष्टश्रवः आत्मभूः अनिरुद्धः अत्रिः ज्ञानमूर्तिः महायशः लोकवीराग्रणिः वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः कल्पवृक्षः कलाधरः अन्नकृष्णुः अचलः रुचिष्णुः विक्रमोन्नतः आयुः शब्दपतिः वेगीप्लवनः शिखिसारथिः असंसृष्टः अतिथिः शक्यप्रमाथिः पादपासनः वसुश्रवः हव्यवाहः प्रतप्तः विश्वभोजनः जप्यः जरादिशमनः लोहितात्मा तनूनुपात बृहदश्व नभो योनिः सुप्रतीकः तमिरत्रः निदाघस्तपनः मेघः स्वक्षः परपुरञ्जय सुखानिलः सुनिष्पन्न सुरभिः शिशिरात्मकः वसंतो माधवः ग्रीष्मः नभस्यः बीजवाहनः अंगिरागुरुः आत्रेयः विमलः विश्ववाहनः पावनः सुमतिर्विद्वानः त्रैविद्यः वरवाहनः मनोर्बुद्धिरहंकारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निः बलनिधिः विगालः विश्वगालवः अघोरः अनुत्तरः यज्ञश्रेष्ठः निःश्रेयस्प्रदः शैलः गगनकुन्दाभः दानवारिः अरिन्दमः रजनीजनकश्चारुः निःशल्यः लोकशल्यधिक् चतुर्वेदः चतुर्भावः चतुरश्चतुर्प्रियः आम्नायः समाम्नायः तीर्थदेव शिवालयः बहुरूपः महारूपः सर्वरूपश्चराचरः न्यायनिर्मायको न्यायी न्यायगम्यः निरंजन सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जन मुण्डः विरूपः विक्रान्तः दण्डी दातः गुणोत्तमः पिङ्गलाक्षः जनाध्यक्षः नीलग्रीवः निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परम ज्योतिः पारम्पयर्फलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः परावरज्ञः वरदः वरेण्यः महास्वनः देवासुरगुरुर्देवः देवासुरनमस्कृतः देवासुरमहामित्रः देवासुरमहेश्वरः देवासुरेश्वरः दिव्यः देवासुरमहाश्रयः देवदेवमयः अचिन्त्यः देवदेवात्मसंभवः सद्योनिः असुरव्याघ्रः देवसिंह दिवाकरः विबुधाग्रच श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखे श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गः नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरः अनंतः नग्नव्रतधरः शुचिः लिंगाध्यक्षः सुराध्यक्षः योगाध्यक्षः युगावः स्वधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षः बीजकर्ता धर्मवृद्धर्म संभवः दंभः अलोभः अर्थविच्छम्भुः सर्वभूत महेश्वरः शमशान नीलयः त्रयक्षः सेतुः अप्रतिमाकृतिः
लोकोत्तरस्फुटालोकः त्र्यम्बकः नागभूषणः अंधकारिः मुखद्वेषी विष्णुकन्धरपातनः हीनदोषः अक्षयगुणः दक्षारिः पूषदन्तभित् धूर्जटी खण्डपरशुः सकलो निष्कलः अनघः अकालः सकलाधारः पाण्डुराभः मृडुनटः पूर्णः पुरैता पुण्यः सुकुमारः सुलोचनः सामज्ञेयप्रियः अक्रूरः पुण्यकीर्तिः अनामयः मनोजवः तीर्थकरः जटिलः जीवितेश्वरः जीवितान्तकरः नित्यः वसुरेता वसुप्रदः सद्गतिः सत्कृतिः सिद्धिः सजातिः खलकंटकः कलाधरः महाकालभूतः सत्यपरायणः लोकलावण्यकर्ता लोकोत्तर सुखालयः चंद्र संजीवन शास्ता लोकगूढ़ः महाधिपः लोकबंधुलोकनाथः कृतज्ञः कीर्तिभूषणः अनपायो अक्षरः कांतः सर्वशस्त्रभूतांवरः तेजोमयो द्युतिधरः लोकानामग्रणिः अणुः सुचिस्मितः प्रसन्नात्मा दुर्जेयः दुरतिक्रमः ज्योतिर्मयः जगन्नाथः निराकारः जलेश्वरः तुम्बवीणः महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्धिः अधोक्षजः अव्यक्तलक्षणो देवः व्यक्ताव्यक्तः विशाम्पतिः वरशीलः वरगुणः सारः मानधनः भयः ब्रह्मा विष्णु प्रजापालः हंसः हंसगतिः वयः वेदा विधाता धाता स्रष्टा हर्ता चतुर्मुखः कैलासशिखरवासी सर्वावासी सदागतिः हिरण्यगर्भः द्रोहिणः भूतपालः भूपतिः सद्योगी योगविद्योगी वरदः ब्राह्मणप्रियः देवप्रियो देवनाथः देवज्ञः देवचिन्तकः विषमाक्षः विशालाक्षः वृषदो वृषवर्धनः निर्ममः निरहङ्कारः निर्मोहः निरुपद्रवः दर्पः दर्पदः दृप्तः सर्वर्तुपरिवर्तकः सहस्रजित् सहस्रार्ची स्निग्ध प्रकृति दक्षिणः भूत भव्य भवन्नाथः प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकार्यक पंडितः निष्कंटकः कृतानंदः निर्व्याजो व्याजमर्दनः सत्यवान सात्विक सत्यकीर्तिः स्नेहकृतागमः अकंपितः गुणग्राही नैकात्मा नैक कर्मकृतः सुप्रीतः सुमुखः सूक्ष्मः सूकरः दक्षिणानीलः नंदी स्कंदधरः धूर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्वः गोविंदः सत्ववाहनः अधृतः स्वधृतः सिद्धः पूतमूर्तिः यशोधनः वराहशृंगधृकशृंगे बलवान एक नायकः श्रुति प्रकाशः श्रुतिमान एक बंधु अनेककृत श्रीवत्सल शिवारंभः शांतभद्रः समः यशः भूषयः भूषणः भूतिः भृतकृत भूतभावनः अकंपः भक्तिकायः कालः नीललोहितः सत्यव्रतः महात्यागी नित्यशान्तिपरायणः परार्थवृत्तिर्वरदः विरक्तः विशारदः शुभदः शुभकर्ता शुभनामः शुभः स्वयं अनर्थितः अगुणः साक्षी अकर्ता कनकप्रभः स्वभावभद्रः मध्यस्थः शत्रुघ्नः विघ्ननाशनः शिखंडी कवची शूली जटी मुंडी च कुंडली अमृत्युः
सर्वदृक् सिंह तेजो राशिर महामणि असंख्येयो अप्रमेय आत्मा वीर्यवान वीर्यकोविदः वेद्यः वियोगात्मा परावर मुनीश्वरः अनुत्तमो दुराधर्षः मधुर प्रियदर्शनः सुरेशः शरणं सर्वः शब्द ब्रह्म सतांगतिः कालपक्षः कालकालः कंकणीकृत वासुकिः महेश्वासः महीभर्ता निष्कलंक विशृंखलः द्युमणिस्तरणिः धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः स्तुत्यः विवडोरस्कः महाभुजः सर्वयोनिः निरांतकः नरनारायण प्रियः निर्लेपो निष्प्रपंचात्मा निवर्यंग व्यंगनाशनः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिः निरंकुशः निर्वद्यमयोपायः विद्याराशिः रसप्रियः प्रशांतबुद्धिः अच्छूणः संग्रही नित्यसुंदरः वैयाघ्रधुर्यः धातृशः शाकल्यः शर्वरीपतिः परमार्थ गुरुर्दत्तः सूरिः आश्रितवत्सलः सोमः रसज्ञ रसदः सर्वसत्वावलंबनः। सूत जी बोले, हे मुनियों, इस प्रकार श्री हरि विष्णु ने प्रतिदिन सहस्त्र नामों का पाठ करके भगवान शिव की स्तुति एवं पूजन कर उनके लिंग पर प्रत्येक नाम पर कमल का पुष्प चढ़ाया। भगवान शिव के प्रत्येक नाम से पहले ओम लगाकर नाम को चतुर्थी विभक्ति में करके यदि अंत में नमः लगाकर संपूर्ण वाक्य का सस्वर उच्चारण करते हुए पूजन अभिषेक आदि किया जाए तो वह परम कल्याणकारी होता है।